देहोऽयं साधनं मुक्तेर्न भोगमात्रसाधनम् दुर्लभो नश्वरश्चायं वारं वारं न लभ्यते देहोऽयं साधनं मुक्तेर्न भोगमात्रसाधनम् देहोऽयं साधनं मुक्तेर्न भोगमात्रसाधनम् देहोऽयं साधनं मुक्तेर्न भोगमात्रसाधनम् दुर्लभो नश्वरश्चायं वारं वारं न लभ्यते दुर्लभो नश्वरश्चायं वारं वारं न लभ्यते दुर्लभो नश्वरश्चायं वारं वारं न लभ्यते देहोऽयं साधनं मुक्तेर्न भोगमात्रसाधनम् दुर्लभो नश्वरश्चायं वारं वारं न लभ्यते देहोऽयं साधनं मुक्तेर्न भोगमात्रसाधनम् दुर्लभो नश्वरश्चायं वारं वारं न लभ्यते देहोऽयं साधनं मुक्तेर्न भोगमात्रसाधनम् दुर्लभो नश्वरश्चायं वारं वारं न लभ्यते।